प्रजाधिपत्याय आयुष्नेन कल्पतां प्राणोष्णेन कल्पतां चक्षुष्णेन कल्पतां श्रोत्रंष्णेन कल्पतां वाक्ष्णेन कल्पतां मनोष्णेन कल्पतां आत्माष्णेन कल्पतां ब्रह्माष्णेन कल्पतां ज्योतिष्णेन कल्पतां सौरष्णेन कल्पतां विष्णुष्णेन कल्पतां ज्योतिष्णेन कल्पताम् ओमस्ताय दुस्तरिक्षसामत्सबृहत्सरथन्तरञ्च सदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवे स्वाहा हरि ओम ऋचम्बा प्रपदे मनोजजुः प्रपदे साम प्राणं प्रपदे चक्षुः सूत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं चक्षुः हृदयस्य मनसो वातितृणो यस्पतिर्मे ततदातु सन्नो भवतु भुवनस्य दुष्पतेः भूर्भुवः स्वः कयानचित्र आभुवदूति सदा वृतः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदा नाम गुंहिष्ठो मत्सदन्दसः दृढाचिदारुजे पशु अवेगुणः सखीनामविता चरित्रेणाम् सतं भवास्योतिभिः कयास्त्वन्न ऊर्जा विप्रमन्दसे बृहन्न कयास्तोतिभ्य आवर इंद्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवतजमा सन्न इंद्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवताग्निः सन्नस्तपतु सूर्यः सन्नः कनिक्रददेवः प्रजन्यो अविपरिखतु अहानि सम्भवन्तु नः सघोरात्रेः प्रतिधीयताम् सन्न इंद्राग्नि भवतामभोभिः सन्न इंद्रावरुणारातभ्य सन्न इंद्रापूर्वणापादसातौ समिन्द्रा सोमा सुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजो रविस्रवन्तु नः श्योना पृथिविनो भवानि चरानि वेसनि दचानः सर्वसप्रधाः आपो इष्टामयो भुवस्तान ऊर्जे ददातन महेरणाय चसेजो वः शिवतमो रसस्य बाधयते हनः उसतीरिव मातरः तस्मा अरङ्गमामभोजस्य छयाय दिन्वथ आपो जनयथाचनः जौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शांति ब्रह्म शांति सर्वगुण शांति शांतिरेव शांति सामा शांतिरेति यते त्रिगुण हमामित्रस्य मात सुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्य हां सुखा सर्वाणि भूतानि समीक्षे मित्रस्य सुखा समीक्षामहे यते त्रिगुण हमाब्जोक्ते सन्दृशिजीभ्या संजोक्ते सन्दृशिजीभ्या सम्म नमस्ते हरसे सोतिके नमस्ते अस्त्वतिके अन्यास्ते पावको अस्मभ्यको शिवो भव नमस्ते अस्तु विदुते नमस्ते स्तनैक्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे ततो यतः समीहसे ततो नो अवयं कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः सुमित्र्यान् आप ओखदयः सन्तु दुर्मित्र्यास्तस्मै सन्तु दोस्मान् द्वैस्ति दन्तवयन्तुक्मः तस्सुदेवहितं पुरुषा शुक्रं सरता पश्येम सरदः सतं जीवेम सरदः शतको शृणुयाम सरदः शतं प्रब्रवाम सरदः शतमदीनाः स्याम सरदः शतं भूयश्च सरदः सदात्त हरिः ओम स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति नः भूखा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिः ददातु ओम पयः पृथिव्यां पय ओखदे कुपयोऽन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मर्जम् ओम विष्णोरराटमसि विष्णोः नग्नेस्थो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विश्ववेद्वा ओम अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा